नृपस्त्रेण तव शिष्येण धीमता अग्रशूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् सौभद्रौ द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं सार्वभीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामादिकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्ये त्यक्तजीविताः ज्ञानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं कृतमे तेषां बलं भीमाभिरक्षितम् अनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तस्सर्व एव हि तस्तसञ्जनयन्नस्मि गुरुवृद्धः पितामहः सिंहनादं विनोद्वैः शङ्करदत्मो प्रतापवान् तथा शङ्खाश्च देव्यश्च परमानकगोमुखाः सहस्रैवाभ्यहन्यन्त शब्दस्तु मलो भवत् तथा श्वेतैर्हरैर्युक्ते भाष्यन्यने स्थितौ माधवः पाण्डवाश्चैव शङ्खं प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्त